प्रधानमंत्री नरेंद्र मोदी अद्य जयपुरे आरक्षि महानिरीक्षकाणां सम्मेलने भागग्रहणं करिष्यति। अद्य सम्मेलनस्य द्वितीय दिवसः। भाजपा दलाध्यक्षः जेपी नड्डा अद्य हरियाणा राज्यस्य पंचकुला क्षेत्रे करिष्यति मार्ग प्रदर्शन यात्राम्। लोकसभा निर्वाचनमालक्ष्य सज्जा भवेत् रणनीतिः। भारतीयान्तरिक्षानुसन्धानम् अद्य स्वीय प्रथमं सौराभियानम् आदित्य L1 इत्येतत् अन्तिमकक्षायां स्थापयिष्यति। लैग्रेंज 1 इत्यत्र बिन्दुमध्ये हेलो ऑर्बिट कक्षायाः करिष्यति सूर्याध्ययनम्। उत्तरभारते शैत्यप्रकोपः अनुवर्तते। ऋतुविज्ञानविभागेन केषुचित् राज्येषु दिवसद्वयं यावत् नारङ्गवर्णीय सञ्चेतनास्ति प्रकटिता। घननिहारस्य अपि सञ्चेतना। अमेरिकादेशस्य पूर्वराष्ट्रपतेः डोनाल्ड ट्रम्पस्य आह्वाने शीर्षन्यायालयस्य वादश्रवणाय सहमतिः। ट्रम्पं राष्ट्रपति निर्वाचनाय अयोग्य घोषणायाः कोलोराडो न्यायालयस्य निर्णयस्य फरवरी मासस्य 8 दिनाङ्के भविष्यति समीक्षा। ICC T20 विश्वचषक स्पर्धायाः कार्यक्रमः अनुवर्तते। जून मासस्य 1 दिनाङ्कतः 29 यावत् वेस्ट इण्डीज अमेरिका दलयोः आहत्य 55 स्पर्धाः। जून मासस्य 9 दिनाङ्के भविष्यति भारत पाकिस्तान दलयोः स्पर्धा। महिला क्रिकेट स्पर्धायां भारतेन प्रथमे T20 स्पर्धायाम् ऑस्ट्रेलिया दलं 9 हानिपुरस्सरं पराजितं। त्रिस्पर्धायाः श्रृङ्खलायां भारतं 1-0। अभिवादये, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ताप्रसारणे। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणः नरेंद्र मोदिनः विद्यालयस्य छात्रैः शिक्षकैः अथ अभिभावकैः समं संवादकार्यक्रमस्य परीक्षा पे चर्चा इत्येतस्य 7व संस्करणाय साम्प्रतं यावत् माइगोव इत्यत्र पटले आहत्य 1 कोटितः अपि अधिकानि पञ्जीकरणानि समाचरितानि। पञ्जीकरणपरा छात्राणामेषा संख्या देशस्य छात्रेषु प्रधानमन्त्रिणा समं संवादार्थं व्यापकम् उत्साहं दर्शयति। अवधेयं यत् एषः कार्यक्रमः जनवरी मासस्य 29 दिनाङ्के प्रातः 11 वादने दिल्लीस्थिते भारतमण्डपम् इत्यत्र स्थले आयोजयिष्यते। कार्यक्रमे प्रायः 400 प्रतिभागिनः सहभागितां समाचरिष्यन्ति। प्रधानमन्त्री नरेंद्र मोदी एतस्य संवादकार्यक्रमस्य परीक्षा पे चर्चा इत्येतस्य संकल्पनां कृतवान्, यत्र न केवलं देशस्य प्रत्युत विदेशेषु अपि निवसन्तः छात्राः, अभिभावकाः, शिक्षकाः च परीक्षासम्बद्धाः चिन्ताः अधिकृत्य अथ विद्यालये अध्ययनान्तरं जीवनम् उद्दिश्य चर्चां समाचरन्ति। एतदायोजनं शिक्षामन्त्रालयस्य विद्यालयीय शिक्षा साक्षरता विभागद्वारा गतेभ्यः 6 वर्षेभ्यः सफलतापूर्वकम् आयोज्यमानमस्ति। प्रधानमंत्री नरेंद्र मोदी राजस्थानस्य यात्रायां गतः आसीत्। सः अद्य अथ श्वः जयपुरस्य राजस्थान अन्ताराष्ट्रिय केन्द्रे आयोज्यमाने ऐषमः आरक्षि महानिदेशक महानिरीक्षकाणाम् अखिल भारतीये त्रिदिवसीये सम्मेलने सहभागितां समाचरेत्। गतदिने समारब्धे त्रिदिवसीये एतस्मिन् सम्मेलने साइबर अपराध आरक्षि व्यवस्थायां प्रौद्योगिक्याः प्रयोगम्, आतंकवाद विरोधी समाह्वानानां, वामपन्थ्युग्रवाद कार्यगृह परिष्करण आंतरिक सुरक्षादि प्रकरणानि सविस्तरं चर्चिष्यन्ते। एतदतिरिच्य आरक्षि व्यवस्थायां सुरक्षायां च आर्टिफिशियल इंटेलिजेंस इति कृत्रिम बुद्धिमत्तया डीप फेक प्रौद्योगिक्या च भविष्ये याः अपि समस्याः समुत्पत्स्यन्ते तासां समाधानमालक्ष्य अपि सम्मेलने चर्चा करिष्यते। अवधेयं यत् एतत् सम्मेलनं प्रमुखकार्याणाम् अभिज्ञानस्य प्रमुखकार्याणां प्रगतेः परीक्षणस्य च अवसरं प्रयच्छति।
यद्धि प्रत्येकस्मिन् वर्षे प्रधानमन्त्रिणः समक्षं प्रस्तूयते। तत्रैव केन्द्रीय गृहमन्त्री अमित शाहः गतदिने आरक्षि सम्मेलनस्य उद्घाटनं कृतवान्। सम्मेलनावधौ गृहमन्त्री देशस्य सेवायै निजप्राणान् समर्पितेभ्यः सैनिकेभ्यः श्रद्धाञ्जलिं समर्पितवान्, तेषां च सर्वोच्च बलिदानं च स्मृतवान्। स्वीये सम्बोधने गृहमन्त्री उक्तवान् यत् देशः अमृतकालं प्रविष्टवान्। अत्रान्तरे अमित शाहः नवशिक्षानीतिविषयम् अथ ब्रिटिश युगस्य विधिनियमस्थाने अपराधिकविधित्रयस्य प्रवर्तनविषयमपि प्रकाशितवान्। सः कथितवान् यत् नवः विधिगतः नियमः दण्डापेक्षया न्यायप्रदाने केन्द्रितः अस्ति। भाजपादलस्य अध्यक्षः जेपी नड्डाः अद्य हरियाणायां पञ्चकूलास्थले मार्गप्रचारं समाचरेत्। एषः मार्गप्रचारः तत्र विभिन्नानि स्थलानि उपेत्य बेला विस्टा इति स्थलं प्राप्स्यति। ततः अनन्तरं भाजपादलाध्यक्षः नड्डाः पीडब्ल्यूडी इति सभागारे दलस्य कार्यकर्तृभ्यः पदाधिकारिभ्यः च संघटनस्य इतोपि सुदृढीकरणार्थं महत्त्वपूर्णान् दिशानिर्देशान् प्रदास्यति। भाजपादलाध्यक्षः जेपी नड्डाः गतरात्रौ पञ्चकूलास्थलं सम्प्राप्य दलस्य कार्यकर्तृणः मिलितवान्। तत्र सम्प्राप्ते सति हरियाणा भाजपा प्रदेशस्य अध्यक्षः नायक सिंह सैनी, विधानसभाध्यक्षः ज्ञानचंद गुप्ता अथ भारतीय जनता पार्टी इति दलस्य राष्ट्रीयः उपाध्यक्षः सौदान सिंहः जेपी नड्डायाः स्वागतं समाचरितवन्तः। सूर्यस्य अध्ययने संलग्नं भारतस्य प्रथमाभियानम् आदित्य L1 इति एतत् अद्य अन्तिमकक्षायां स्थापयिष्यते। एतेन सममेव सूर्यस्य गतिविधीनाम् अध्ययने समुत्सुकेषु शीर्षदेशेषु भारतस्य समावेशः भविष्यति। भारतस्य प्रथमाभियानम् आदित्य L1 इति लैग्रेंज 1 इत्यत्र बिन्दुमध्ये हेलो ऑर्बिट कक्षायां स्थितस्य सूर्यस्य अध्ययनं करिष्यति। पश्चिमबंगाले संदेशखाली इत्यत्र प्रवर्तननिदेशालयस्य दलस्योपरि आक्रमणस्य जनाः निन्दां कुर्वन्ति, सममेव घटनायाः अन्वीक्षणाय याचनामपि कुर्वन्ति। पश्चिमबंगाले प्रवर्तननिदेशालयस्य दले आक्रमणविषये केन्द्रीयमन्त्री निशिथ प्रामाणिकः उक्तवान् यत् संदेशखाली इत्यत्र यदभवत् सः तस्य कट्वालोचनां करोति। एतद् न केवलं केन्द्रीयाभिकरणे आक्रमणम् अस्ति, अपितु सम्पूर्णसंविधाने आक्रमणमस्ति। पश्चिमबंगाले अनारतम् एतादृश्यः घटनाः जायमानाः सन्ति। जब कोई भी राज्य पर ऐसा घटना बार बार घटते हैं तो ये प्रमाणित करते हैं कि उस राज्य की जो राज्य सरकार है वो लॉ एंड ऑर्डर मेंटेन करने में पूरी तरह से फेलियर है, और ये भी प्रमाणित करते हैं कि उस राज्य का जो लॉ एंड ऑर्डर है पूरी तरह से कोलैप्स हो चुका है। तत्रैव पश्चिमबंगाले एतस्मिन् प्रकरणे भाजपादलस्य सांसदः लॉकेट चटर्जी उक्तवान् यत् अद्य पश्चिमबंगालाय दुर्दिनमस्ति। देशस्य जनता एतादृशकृत्यं कर्तृभ्यः 24,200 अर्थात एतस्मिन् वर्षे एव प्रत्युत्तरं दास्यति। आज पश्चिम बंगाल के लिए ब्लैक डे है। जब इंक्वायरी करने के लिए सेंट्रल आधिकारिक जाएंगे, ईडी सीबीआई जाएंगे, तो उसको छुपाने के लिए, उसको दबाने के लिए आधिकारिक के ऊपर अटैक हो रहा है। हमारे ऊपर तो अटैक होते हैं, गाड़ी तोड़ते हैं, सब कुछ करते हैं। हम लोग पॉलिटिकल काम करते हैं, दूसरा पॉलिटिकल पार्टी से है, लेकिन अभी जो इंक्वायरी कर रहे हैं उसके ऊपर भी ये सब चल रहा है। गाड़ी तोड़ दिया, किसी का सर फटा दिया। तो मतलब ये जो चल रहा है इसमें तो जो लोग ईडी सीबीआई जो लोग जा रहा है, इसको तो रिस्पॉन्सिबिलिटी राज्य सरकार का है। उसका सुरक्षा देना तो राज्य सरकार का काम होता है। उल्टा राज्य सरकार और उतना आदमी को देके, उसका गुंडा बाहिनी को देके, उसको रोकने के लिए उसके ऊपर आक्रमण कर रहा है, अटैक कर रहा है। बहुत दुख का बात है। ये जवाब 2024 में पश्चिम बंगाल का जनता ने देंगे। गतदिने अर्थात जनवरी मासस्य 5मे दिनाङ्के योगदा सत्संग सोसाइटी इत्यस्याः संस्थायाः संस्थापकस्य परमहंस योगानन्दस्य जन्मजयन्ती नोएडा स्थिते आश्रमे आचरितं गता। एतस्मिन् अवसरे क्रियायोग पाठमालायाः नूतनस्य हिंदी संस्करणस्य लोकार्पणम् अभवत्।
हिन्दीभाषायां प्रकाशितस्य एतस्य नूतनसंस्करणस्य विमोचनं योगदा सत्संग सोसाइटी इत्यस्याः संस्थायाः वरिष्ठः सन्यासी स्वामी ईश्वरानन्दगिरिः अकरोत्। एतस्मिन् अवसरे सहस्राधिकाः क्रियायोगाभ्यासिनः अथ च योगप्रेमिणः उपस्थिताः अभवन्। स्वामी ईश्वरानन्दगिरिवर्यः संसूचितवान् यत् एतस्यां पाठमालायां क्रियायोगस्य विज्ञानं निरूपितमस्ति। उत्तरभारते शैत्यप्रकोपः प्रतिदिनम् अनुवर्तते। ऋतुविज्ञानविभागेन पञ्जाब, हरियाणा, दिल्ली, उत्तरप्रदेश, राजस्थानेषु दिवसद्वयं यावत् नारङ्गवर्णीयसंचेतना अथ घननीहारस्य अपि संचेतना प्रकटितास्ति। संयुक्तराज्य अमेरिकादेशस्य पूर्वराष्ट्रपतेः डोनाल्ड ट्रम्प इत्येतस्य आह्वाने शीर्षन्यायालयः वादश्रवणाय सहमतिं प्रदत्तवान्। ध्येयं यत् ट्रम्प इत्येतस्य राष्ट्रपतिनिर्वाचनाय अयोग्यघोषणायाः कोलोराडो न्यायालयस्य निर्णयस्य फरवरी मासस्य 8 दिनाङ्के समीक्षा भविष्यति। गतदिने मुम्बै क्रीडाङ्गणे क्रीडितायाः महिला क्रिकेट् स्पर्धायाः प्रथमायां 20-20 स्पर्धायां भारतेन ऑस्ट्रेलियादलं 9 स्तोभहानिपुरस्सरं पराजितम्। इत्थं त्रिस्पर्धाशृङ्खलायाः स्पर्धाक्रमे भारतम् एकाङ्केन अग्रेसरं सञ्जातम्। ICC 20-20 विश्वचषकस्पर्धा अनुवर्तमानास्ति। जून मासस्य प्रथमदिनाङ्कतः 9 यावत् वेस्ट इण्डीज़ संयुक्तराज्य अमेरिका दलयोः आहत्य 55 स्पर्धाः आयोजयिष्यन्ते। तावत् जून मासस्य 9 दिनाङ्के भारत पाकिस्तान दलयोः मध्ये स्पर्धा भविष्यति। प्रिय वीक्षकाः, वार्तावली कार्यक्रमस्य अभिनवाङ्कस्य प्रसारणम् अद्य सायं 6:30 भविष्यति। अस्य च पुनः प्रसारणं रविवासरे प्रातः 7:30 भविष्यति। यदा अयोध्यानगरे भगवत्स्वरूपस्य श्रीरामस्य बालस्वरूपस्य विधास्यते प्राणप्रतिष्ठा। विना वेदं विना गीतां विना रामायणं कथां विना कविं कालिदासं भारतं भारतं नहीं। भक्त भीति भंजनं भजेह राममद्वयं राम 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 राम। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्। दुग्धं दधिघृतं क्रमात्। यदा अयोध्यानगरे भगवत्स्वरूपस्य श्रीरामस्य बालस्वरूपस्य विधास्यते प्राणप्रतिष्ठा। विना वेदं विना गीतां विना रामायणं कथां विना कविं कालिदासं भारतं भारतं नहीं। भक्त भीति भंजनं भजेह